त्वदन्यपाणिभ्यां त्वदन्यपाणिभ्याम् अभयवरदो दैवतगणः अभयवरदो दैवतगणः त्वमेका नैवासि त्वमेका नैवासि प्रकटितवराभीच्यभिनया प्रकटितवराभीच्यभिनया भयात्रातुं दातुं भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ तव हि चरणावेव निपुणौ त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीच्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वाम् आराध्य प्रणतजनसौभाग्यजननीं प्रणतजनसौभाग्यजननी पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत् पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महतां हरिस्त्वाम् आराध्य प्रणतजनसौभाग्यजननीं पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति मोहाय महताम्। ఆరో శ్లోకం. ధనుః పౌష్పం మౌర్వీ మధుకరమయీ పంచవిసికాః వసంతః సామంతో మలయమరు దాయోధనరదః తథాప్యేకः సర్వం హిమగిరిసుతే కామపి కృపాం అపాంగాత్తే లబ్ధ్వా జగదిద మనంగో విజయతే. ధనుః పౌష్పం మౌర్వీ మధుకరమయీ పంచవిసికాః వసంతః సామంతో మలయమరుదాయోధనరదః తథాప్యేకः సర్వం హిమగిరిసుతే కామపి కృపాం అపాంగాత్తే లబ్ధ్వా జగదిదమనంగో విజయతే.